तुल्यवेगं जितेन्द्रियं वरिष्ठम् वातात्मजं वानरयुधमुख्यं श्रीरामदूतं शिरसा नमामि अञ्जनानन्दनं वीरं जानकी कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करं गोष्पदीकृतवारासीं मसकीकृतराक्षसन् रत्नं वन्दे अनिलात्मजम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतीं वन्दे वन्देवानरनारसिंहगरात् क्रोडास्य वक्त्राञ्चितम् नानालङ्करणं त्रिपञ्चनयनं दे दीप्यमानं रुचां हस्ताभ्यैरसिखेटपुस्तकसुधाभाण्डां कुशात्रीन्हलं खट्वाङ्गौ परिवृक्षधृत् दश भुजं सर्वारि गर्वापहम् सर्वारिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापहम् सीतान्वेषण तत्सरं कपिवरं कोटीन्दुसूर्यप्रभं लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देव देव विनुतं काकुत्सदूतं भजे बुद्धिर्बलं यशो धैर्यं निर्भयत्वमरोगदा अजाद्यं वाक्पटुत्वं च हनुमत्स्मरणाद्भवेत् श्रीसीता समेत श्रीरामपादसेवा धुरन्धराय नमः श्रीसीता समेत श्रीरामपादसेवा दुरन्धराय नमः श्री श्री जायामि ध्यानं समर्पयामि आगच्छ हनुमद्देवां सुवच्चलया सहस्रपूजासमाप्तिपर्यन्तं भव सन्निहितो मुदा श्रीहनुमते नमः आवाहयामि आवाहनं समर्पयामि भीमाग्रजमहाप्राज्ञत्वं ममाभिमुखो भी भव श्रीरामसेवक श्रीमान् प्रसीदजगतां पते हे स्वामिन् स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु देव देव केशरी प्रियनन्दन रत्नसिंहासनं तुभ्यं दास्यामि हनुमत्प्रभु श्री आञ्जनीयाय नमः नवरत्नखचितस्वर्णसिंहासनं समर्पयामि योगिध्येयाङ्घ्रिपद्माय जगतां पतये नमः पाद्यं मयार्पितं देव गृहाणपुरुषोत्तम श्रीवायुपुत्राय नमः पादयोपाद्यं समर्पयामि लक्ष्मणप्राणसंरक्ष सीताशोकविनाशनः गृहाणाज्ञं मया दत्तम् अञ्जनाप्रियनन्दना महाबलाय नमः महा हस्तयो अर्घ्यं वालाग्रसेतु बालाग्रसेतुबन्धाय शताननवधाय च तुभ्यमाचमनं दत्ता। प्रतिगृह्णाश्वी मारुती श्रीरामेष्टाय नमः मुखे आचमनीयं समर्पयामि अर्जुनध्वजसंवासदशाननमदापहा मधुपर्कं प्रदशामि हनुमत्प्रतिगृह्यतां फल्गुणसखाय नमः मधुपर्कं समर्पयामि गङ्गादि सर्वती तेभ्यः समानीतैर्यबोदकैः भवतं स्नायिष्यामि कपिनायकगृह्यतां पिङ्गाक्षाय नमः शुद्धोदकस्नानं समर्पयामि पीताम्बरमिदं तुभ्यम् तप्तहाटकसन्निभं दास्यामि वानरश्रेष्ठ सङ्गृहाण ते अमितविक्रमाय नमः वस्त्रयुग्मुं समर्पयामि ब्रह्मासूत्रमिदं दिव्यं मुक्तादामोपशोभितं दामोपशोभितं स्वीकुरुष्वाञ्जनीपुत्र भक्तरक्षणतत्परा उधतिक्रमणाय नमः यज्ञोपवीतं समर्पयामि उत्तरीयं तु दास्यामि संसारोत्तारकारणा गृहाणरमया प्रीत्या स्तवतोऽस्मि स्तव पादयोः सीताशोकविनाशकाय नमः उत्तरीयं समर्पयामि भूषणानि महर्षाणि किरीटप्रमुख्याव्यहं तुभ्यं दास्यामि सर्वेश गृहाणकपिनायका लक्ष्मणप्राणदाताय नमः आभरणानि समर्पयामि कस्तूरीकुङ्कुमान्मिश्रं दशग्रीव दशग्रीवदर्पहाय नमः दिव्यश्रीचन्दनं समर्पयामि सादीयानक्षतान् रम्यान् पद्मरागसमप्रभान् अखण्डान् खण्डितद्वान्तस्वीकुरुष्वदयानिधि श्रीसीतासमेत श्रीरामपादसेवादुरन्धराय नमः अक्षतान् समर्पयामि रघुनाधाय नाय सीताय पतये नमः रघुनाधाय नाधाय सीताय पतये नमः रघुनाधाय नाधाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम रामरणकर्कश राम राम शरणं भव राम राम श्रीराम राम राबेती रमी रमेरामि मनोरमी सहस्रनाम तत्तुल्यं रामनामवराननी ॐ शान्ति शान्ति शान्तिः मनोयवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमताम्बरिष्ठं वातात्मजं मुख्यं। श्रीरामदूतं शिरसा नमामि अञ्जनानन्दनं वीरं जानकी शोकनाशनं वन्दे लङ्काभयङ्करं गोष्पदीकृतवारासीं मसकीकृतराक्षसन् रत्नं वन्दे निनात्मजं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिम् ष्पवारि परिपूर्णलोचनं मारुतीं नमतराक्षसान्तकम् वन्देवानरनारसिंहगगरात् क्रोडास्य वक्त्राञ्चितं नानालङ्करणं त्रिपञ्चनयनं देदीप्यमानं दीप्यमानं रुचाम् पुस्तकसुधाभाण्डं कुशाद्रीन्हलं खड्वाङ्गोपनिवृक्षधृत् दश भुजं सर्वारि गर्वापहम् सर्वारिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापहम् सीतान्वेषण तत्सरं कपिवरं कोटीन्दुसूर्यप्रभं लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेव काकुत्सदूतं भजे बुद्धिर्बलं धैर्यं निर्भयत्वमरोगता अजाद्यं वाक्पटुत्वं च हनुमत्स्मरणाद्भवेत् श्रीसीतासमेत श्रीरामपादसेवाधुरन्धराय नमः श्रीसीता समेत श्रीरामपादसेवा दुरन्धराय नमः जायामि ध्यानं समर्पयामि आगच्छ हनुमद्देवा त्वं सुवर्चलया सहस्रपूजासमाप्तिपर्यन्तं भव मुदा श्रीहनुमते नमः आवाहयामि आवाहनं समर्पयामि भीमाग्रजमहाप्राज्ञत्वं ममाभिमुखो भव श्रीरामसेवक श्रीमान् जगतां पते हे स्वामिन् स्थिरो भव वरदो भवा सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु जगन्नाथ प्रियनन्दना रत्नसिंहासनं तुभ्यं दास्यामि हनुमत्प्रभु श्री आञ्जनीयाय नमः नवरत्नखचितस्वर्णसिंहासनं समर्पयामि योगिध्येयाङ्घ्रिपद्माय जगतां पतये नमः पाद्यं मयार्पितं देव पुरुषोत्तम श्रीवायुपुत्राय नमः पादयोपाद्यं समर्पयामि लक्ष्मणप्राणसंरक्ष सीताशोकविनाशनः गृहाणाज्ञं मया दत्तम् अञ्जनाप्रियनन्दन महाबलाय नमः महा, हस्तयोर्घ्यं समर्पयामी बालाग्रसेतुबन्धाय शताननबाय च तुभ्यमाचमनं दत्ता प्रतिगृह्णाश्वीमारुती श्रीरामेष्टाय नमः मुखे आचमनीयं समर्पयामि अर्जुनध्वजसंवासदशाननमदापः मधुपर्कं प्रदशामि हनुमत्प्रतिगृह्यतां फल्गुणसखाय नमः मधुपर्कं समर्पयामि गङ्गादि सर्वती तेभ्यः समानीतैर्यवोदकैः भवतं स्नायिष्यामि कपिनायकगृह्यतां पिङ्गाक्षाय नमः शुद्धोदकस्नानं समर्पयामि पीताम्बरमिदं तुभ्यं तप्तहाटकसन्निभम् दास्यामि वानरश्रेष्ठ सङ्गृहाण नमोस्तु ते अमितविक्रमाय नमः वस्त्रयुग्मं समर्पयामि ब्रह्मासूत्रमिदं दिव्यं मुक्तादामोपशोभितं दामोपशोभितं स्वीकुरुष्वाञ्जनीपुत्र भक्तरक्षणतत्परा उधतिक्रमणाय नमः यज्ञोपवीतं समर्पयामि उत्तरीयं तु दास्यामि संसारोत्तारकारणा गृहाणरमया प्रीत्या स्तवतोऽस्मि स्तव पादयोः सीताशोकविनाशकाय नमः उत्तरीयं समर्पयामि भूषणानि महर्षाणि किरीटप्रमुख्याव्यहं तुभ्यं दास्यामि सर्वेश गृहाणकपिनायक लक्ष्मणप्राणदाताय नमः आभरणानि समर्पयामि कस्तूरीकुङ्कुमान्मिश्रं दशग्रीव दशग्रीवदर्पहाय नमः दिव्यश्रीचन्दनं समर्पयामि सादीयानक्षतान् रम्यान्, पद्मरागसमप्रभान् अखण्डान् श्रीरामपादसेवा श्रीसीतासमेतश्रीरामपादसेवादुरन्धराय नमः अक्षतान् समर्पयामि रघुनाधाय नाधाय सीताय पतये नमः रघुनाधायनाधाय सीताय पतये नमः रघुनाधाय नाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम रणकर्कश राम राम शरणं भव राम राम श्रीराम राम राबेती रमे रामि मनुरमी सहस्रनाम तत्तुल्यं रामनामवराननी ॐ शान्ति शान्ति शान्तिः